ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे विद्युद्दामस्सभप्रभां रघुपति स्कन्धस्थितां भीषणां कन्याभिक्करवालखेटविलसत् दस्ताभिरासेवितां हस्तैश्चक्रधरालिखेटविशकां श्चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। कात्यायना प्रवक्ष्यामि मूर्तिं दशभुजां तथा त्रायाणामपि देवानाम् अनुकारणकारिणीम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे जटाजुटसमायुक्तार् मन्धेर्तु कृतशेखरां लोचनत्रयसंयुक्तां पद्मेन्दुसदृशाम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे हतसे पुष्पवर्णाभां सुप्रतिष्ठां प्रलोचनां नवयौवनसम्पन्नां सर्वाभरणभूषिताम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चे सुचारुदशनां ततो पिन्नोन्नतां पयोधरां त्रिभङ्गं स्थानसंस्थानां महिषासुरमर्दिनीम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चे त्रिशूलं दक्षिणे दद्यात् खड्गं चक्रं क्रमादधः तीक्ष्णबाणं तथा शक्तिं वामितोऽपि न बोधता। ऐं ह्रीं क्लीं चामुण्डायै विच्चे खेटकं पूर्णचापञ्च पाशमं कुशमूर्ध्वतः घण्टां वा परशुं वापि वामतः सन्निवेशयेद। ऐं ह्रीं क्लीं चामुण्डायै विच्चे अधस्तात् महिषं तद वक्यं शरस्कं प्रदर्शयेद शिरच्छेदो भवद्वस्य दानवं खड्गपाणिनम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चे हृदे शूलेन निर्भिन्नं निर्ददन्त्रं विभूषितं रक्तरक्तीकृताङ्गश्च रक्तं विस्पारिते क्षणम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चे वेष्टितं नागपाशेन भ्रुकुटे भीषणाननां सपाशवामहस्तेन घृतं केशं च दुर्गया घृतं केशं च दुर्लया। ऐं ह्रीं क्लीं चामुण्डायै विच्चे वन्दे वाञ्छितलाभाय चरदातु कृतशेखरां वृषारूढां शूलधां शैलपुत्रे यशस्विनीं शैलपुत्रै नमः। ऐं ह्रीं क्लीं चामुण्डायै विच्चे दधानाकरपद्माभ्याम् अक्षमालां कमण्डलुं देवी प्रसीदतु मयि ब्रह्मचारी नुरत्तमा ब्रह्मचारी दुर्गायै नमः। ऐं ह्रीं क्लीं चामुण्डायै विच्चे पिण्डजप्रवरारूढा चण्डकोपास्त्रिकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता चन्द्रघण्टिका दुर्गादेव्यै नमः। ऐं ह्रीं क्लीं चामुण्डायै विच्चे सुरासम्पूर्णकलशं रुधिराप्तूतमेव च दधानां हस्तपद्भाभ्यां कुष्माण्डा शुभदास्तु मे कुष्माण्डा दुर्गादेव्यै नमः। ऐं ह्रीं क्लीं चामुण्डायै विच्चे सिंहागतगतां नित्यं पद्माञ्चितकरद्वयां शुभदास्तु सदा देवी स्कन्धमाता यशस्विनी स्कन्धमाता दुर्गायै नमः। ऐं ह्रीं क्लीं चामुण्डायै विच्चे चन्द्रहासोज्ज्वलकरा
शार्दूलवरवाहना कात्यायनीं शुभं दयात् देवी दानवघातिनी कात्यायनी दुर्गायै नमः। एकवेणी जपाकर्ण पुराणगणाखरस्थिता लम्बोष्ठीं कर्णिकाकर्णी तैलाभ्यक्तशरीरिणी वामपादो सल्लोह लताकण्टकभूषणा वर्धं मूर्धं ध्वजा कृष्णा कालरात्रि भयङ्करे श्वेतरूढे समारूढा श्वेताम्बरधता शुचिः महागौरी शुभं दधान् महादेव प्रमोददा सिद्धं गन्धर्वयद्दाक्षैर्सुरेतेऽपिरैरपि सेव्यमाना सदा भूयात् सिद्ध्यदा सिद्ध्यदायिनी सिद्ध्यदा सिद्ध्यदायिनी ॐ नमः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे विद्युद्दामस्सभप्रभां रघुपति स्कन्धस्थितां भीषणां कन्याभिक्करवालखेटविलसत् दस्ताभिरासेवितां हस्तैश्चक्रधरालिखेटविशकां श्चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। कात्यायना प्रवक्ष्यामि मूर्तिं दशभुजां तथा त्रायाणामपि देवानाम् अनुकारणकारिणीम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे जटाजुटसमायुक्तार् मन्धेर्तु कृतशेखरां लोचनत्रयसंयुक्तां पद्मेन्दुसदृशाम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे हतसे पुष्पवर्णाभां सुप्रतिष्ठां प्रलोचनां नवयौवनसम्पन्नां सर्वाभरणभूषिताम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चे सुचारुदशनां ततो पिन्नोन्नतां पयोधरां त्रिभङ्गं स्थानसंस्थानां महिषासुरमर्दिनीम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चे त्रिशूलं दक्षिणे दद्यात् खड्गं चक्रं क्रमादधः तीक्ष्णबाणं तथा शक्तिं वामितोऽपि न बोधता। ऐं ह्रीं क्लीं चामुण्डायै विच्चे खेटकं पूर्णचापञ्च पाशमं कुशमूर्ध्वतः घण्टां वा परशुं वापि वामतः सन्निवेशयेद। ऐं ह्रीं क्लीं चामुण्डायै विच्चे अधस्तात् महिषं तद वाक्यं शरस्कं प्रदर्शयेद शिरच्छेदो भवद्वस्य दानवं खड्गपाणिनम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चे हृदे शूलेन निर्भिन्नं निर्ददन्त्रं विभूषितं रक्तरक्तीकृताङ्गश्च रक्तं विस्फारिते क्षणम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चे वेष्टितं नागपाशेन भ्रुकुटे भीषणाननां सपाशवामहस्तेन घृतं केशं च दुर्गया घृतं केशं च दुर्लया। ऐं ह्रीं क्लीं चामुण्डायै विच्चे वन्दे वाञ्छितलाभाय चरदातु कृतशेखरां वृषारूढां शूलधां शैलपुत्रे यशस्विनीं शैलपुत्रये नमः। ऐं ह्रीं क्लीं चामुण्डायै विच्चे दधानाकरपद्माभ्याम् अक्षमालां कमण्डलुं देवी प्रसीदतु मयि ब्रह्मचारी नुलत्तमा ब्रह्मचारी दुर्गायै नमः। ऐं ह्रीं क्लीं चामुण्डायै विच्चे
पिण्डजप्रवरारूढा चण्डकोपास्त्रिकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता चन्द्रघण्टिका दुर्गादेव्यै नमः। ऐं ह्रीं क्लीं चामुण्डायै विच्चे सुरासम्पूर्णकलशं रुधिराप्तूतमेव च दधानां हस्तपद्भाभ्यां कुष्माण्डा शुभदास्तु मे। कुष्माण्डा दुर्गादेव्यै नमः। ऐं ह्रीं क्लीं चामुण्डायै विच्चे सिंहागतगतां नित्यं पद्माञ्चितकरद्वयां शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। स्कन्दमाता दुर्गायै नमः। ऐं ह्रीं क्लीं चामुण्डायै विच्चे चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनीं शुभं दयात् देवी दानवघातिनी। कात्यायनी दुर्गायै नमः। एकवेणी जपाकर्ण पुराणगणाखरस्थिता लम्बोष्ठीं कर्णिकाकर्णी तैलाभ्यक्तशरीरिणी वामपादो सल्लोह लताकण्टकभूषणा वर्धं मूर्धं ध्वजा कृष्णा कालरात्रि भयङ्करे श्वेतरूढे समारूढा श्वेताम्बरधता शुचिः महागौरी शुभं दधान् महादेवप्रमोददा सिद्धं गन्धर्वयद्दाक्षैर्सुरेतेऽपिरैरपि सेव्यमाना सदा भूयात् सिद्ध्यदा सिद्ध्यदायिनी सिद्ध्यदा सिद्ध्यदायिनी। ॐ नमः ते। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे विद्युद्दामस्सभप्रभां रघुपति स्कन्धस्थितां भीषणां कन्याभिक्करवालखेटविलसत् धस्ताभिरासेवितां हस्तैश्चक्रधरालिखेटविशकां श्चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। कात्यायना प्रवक्ष्यामि मूर्तिं दशभुजां तथा त्रायाणामपि देवानाम् अनुकारणकारिणीम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे जटाजुटसमायुक्तार् मन्धेर्तु कृतशेखरां लोचनत्रयसंयुक्तां पद्मेन्दुसदृशां। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे हतसे पुष्पवर्णाभां सुप्रतिष्ठां प्रलोचनां नवयौवनसम्पन्नां सर्वाभरणभूषितां। ऐं ह्रीं क्लीं चामुण्डायै विच्चे सुचारुदशनां तदा पिन्नोन्नतां पयोधरां त्रिभङ्गं स्थानसंस्थानां महिषासुरमर्दिनीम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चे त्रिशूलं दक्षिणे दद्यात् खड्गं चक्रं क्रमादधः तीक्ष्णबाणं तथा शक्तिं वामितोऽपि न बोधता। ऐं ह्रीं क्लीं चामुण्डायै विच्चे खेटकं पूर्णचापञ्च पाशमं कुशमूर्ध्वतः घण्टा वा परशुं वापि वामतः सन्निवेशयेद। ऐं ह्रीं क्लीं चामुण्डायै विच्चे अधस्तात् महिषं तदा वाक्यं शरस्कं प्रदर्शयेद शिरच्छेदो भवद्वस्य दानवं खड्गपाणिनम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चे हृदे शूलेन निर्भिन्नं निर्ददन्त्रं विभूषितं रक्तरक्तीकृताङ्गश्च
रक्तं विस्फारिते क्षणम् ऐं ह्रीं क्लीं चामुण्डायै विच्चे वेष्टितं नागपाशेन भ्रुकुटे भीषणानना सपाशवामहस्तेन घृतं केशं च दुर्गया घृतं केशं च दुर्लया ऐं ह्रीं क्लीं चामुण्डायै विच्चे वन्दे वाञ्छितलाभाय चरधातु कृतशेखरां वृषारूढां शूलधां शैलपुत्रे यशस्विनीं शैलपुत्रये नमः ऐं ह्रीं क्लीं चामुण्डायै विच्चे दधानाकरपद्माभ्याम् अक्षमालां कमण्डलुं देवी प्रसीदतु मयि ब्रह्मचारी नुलत्तमा ब्रह्मचारी दुर्गायै नमः ऐं ह्रीं क्लीं चामुण्डायै विच्चे पिण्डजप्रवरारूढा चण्डकोपास्त्रिकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता चन्द्रघण्टिका दुर्गादेव्यै नमः ऐं ह्रीं क्लीं चामुण्डायै विच्चे सुरासम्पूर्णकलशं रुधिराप्तूतमेव च दधानां हस्तपद्भाभ्यां कुष्माण्डा शुभदास्तु मे कुष्माण्डा दुर्गादेव्यै नमः ऐं ह्रीं क्लीं चामुण्डायै विच्चे सिंहागतगतां नित्यं पद्माञ्चितकरद्वयां शुभदास्तु सदा देवी स्कन्धमाता यशस्विनी स्कन्धमाता दुर्गायै नमः ऐं ह्रीं क्लीं चामुण्डायै विच्चे चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनीं शुभं दयात् देवी दानवघातिनी कात्यायनी दुर्गायै नमः एकवेणी जपाकर्ण पुराणगणाखरस्थिता लम्बोष्ठीं कर्णिकाकर्णी तैलाभ्यक्तशरीरिणी वामपादो सल्लोह लताकण्टकभूषणा वर्धं मूर्धं ध्वजा कृष्णा कालरात्रि भयङ्करे श्वेतरूढे समारूढा श्वेताम्बरधता शुचिः महागौरी शुभं दधान् महादेवप्रमोददा सिद्धं गन्धर्वयद्दाक्षैर्सुरेतेऽपिरैरपि सेव्यमाना सदा भूयात् सिद्ध्यदा सिद्ध्यदायिनी सिद्ध्यदा सिद्ध्यदायिनी ॐ नमयते ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे विद्युद्दामस्सभप्रभां रघुपति स्कन्धस्थितां भीषणां कन्याभिक्करवालखेटविलसत् धस्ताभिरासेवितां हस्तैश्चक्रधरालिखेटविशकां श्चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे कात्यायना प्रवक्ष्यामि मूर्तिं दशभुजां तथा त्रायाणामपि देवानाम् अनुकारणकारिणीम् ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे जटाजुटसमायुक्तार् मन्धेर्तु कृतशेखरां लोचनत्रयसंयुक्तां पद्मेन्दुसदृशां ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे हतसे पुष्पवर्णाभां सुप्रतिष्ठां प्रलोचनां नवयौवनसम्पन्नां सर्वाभरणभूषितां ऐं ह्रीं क्लीं चामुण्डायै विच्चे सुचारुदशनां तत पिन्नोन्नतां पयोधरां त्रिभङ्गं स्थानसंस्थानां महिषासुरमर्दिनीं
ऐं ह्रीं क्लीं चामुण्डायै विच्चे त्रिशूलं दक्षिणे दद्यात् खड्गं चक्रं क्रमादधः तीक्ष्णबाणं तथा शक्तिं वामितोऽपि न बोधता ऐं ह्रीं क्लीं चामुण्डायै विच्चे खेटकं पूर्णचापञ्च पाशमं कुशमूर्ध्वतः घण्टा वा परशुं वापि वामतः सन्निवेशयेद ऐं ह्रीं क्लीं चामुण्डायै विच्चे अधस्तात् महिषं तद वाक्यं शरस्कं प्रदर्शयेद शिरच्छेदो भवद्वस्य दानवं खड्गपाणिनम् ऐं ह्रीं क्लीं चामुण्डायै विच्चे हृदे शूलेन निर्भिन्नं निर्ददन्त्रं विभूषितं रक्तरक्तीकृताङ्गश्च रक्तं विस्फारिते क्षणम् ऐं ह्रीं क्लीं चामुण्डायै विच्चे वेष्टितं नागपाशेन भ्रुकुटे भीषणानना सपाशवामहस्तेन घृतं केशं च दुर्गया घृतं केशं च दुर्लया ऐं ह्रीं क्लीं चामुण्डायै विच्चे वन्दे वाञ्छितलाभाय चरदातु कृतशेखरां वृषारूढां शूलधां शैलपुत्रे यशस्विनीं शैलपुत्रये नमः ऐं ह्रीं क्लीं चामुण्डायै विच्चे दधानाकरपद्माभ्याम् अक्षमालां कमण्डलुं देवी प्रसीदतु मयि ब्रह्मचारी नुलत्तमा ब्रह्मचारी दुर्गायै नमः ऐं ह्रीं क्लीं चामुण्डायै विच्चे पिण्डजप्रवरारूढा चण्डकोपास्त्रिकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता चन्द्रघण्टिका दुर्गादेव्यै नमः ऐं ह्रीं क्लीं चामुण्डायै विच्चे सुरासम्पूर्णकलशं रुधिराप्तूतमेव च दधानां हस्तपद्भाभ्यां कुष्माण्डा शुभदास्तु मे कुष्माण्डा दुर्गादेव्यै नमः ऐं ह्रीं क्लीं चामुण्डायै विच्चे सिंहागतगतां नित्यं पद्माञ्चितकरद्वयां शुभदास्तु सदा देवी स्कन्धमाता यशस्विनी स्कन्धमाता दुर्गायै नमः ऐं ह्रीं क्लीं चामुण्डायै विच्चे चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनीं शुभं दयात् देवी दानवघातिनी कात्यायनी दुर्गायै नमः एकवेणी जपाकर्ण पुराणगणाखरस्थिता लम्बोष्ठीं कर्णिकाकर्णी तैलाभ्यक्तशरीरिणी वामपादो सल्लोह लताकण्टकभूषणा वर्धं मूर्धं ध्वजा कृष्णा कालरात्रि भयङ्करे श्वेतरूढे समारूढा श्वेताम्बरधता शुचिः महागौरी शुभं दधान् महादेवप्रमोददा सिद्धं गन्धर्वयद्दाक्षैर्सुरेतेऽपिरैरपि सेव्यमाना सदा भूयात् सिद्ध्यदा सिद्ध्यदायिनी सिद्ध्यदा सिद्ध्यदायिनी ॐ नमयते ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे विद्युद्दामस्य भप्रभां रघुपति स्कन्धस्थितां भीषणां कन्याभिक्करवालखेटविलसत् धस्ताभिरासेवितां हस्तैश्चक्रधरालिखेटविशकां श्चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे कात्यायना प्रवक्ष्यामि
मूर्तिं दशभुजां तथा त्रायाणामपि देवानाम् अनुकारणकारिणीम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे जटाजुटसमायुक्तार् मन्धेर्तु कृतशेखरां लोचनत्रयसंयुक्तां पद्मेन्दुसदृशाम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे हतसे पुष्पवर्णाभां सुप्रतिष्ठां प्रलोचनां नवयौवनसम्पन्नां सर्वाभरणभूषिताम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चे सुचारुदशनां तत पिन्नोन्नतां पयोधरां त्रिभङ्गं स्थानसंस्थानां महिषासुरमर्दिनीम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चे त्रिशूलं दक्षिणे दद्यात् खड्गं चक्रं क्रमादधः तीक्ष्णबाणं तथा शक्तिं वामितोऽपि न बोधता। ऐं ह्रीं क्लीं चामुण्डायै विच्चे खेटकं पूर्णचापञ्च पाशमं कुशमूर्ध्वतः घण्टां वा परशुं वापि वामतः सन्निवेशयेद। ऐं ह्रीं क्लीं चामुण्डायै विच्चे अधस्तात् महिषं तद वक्यं शरस्कं प्रदर्शयेद शिरच्छेदो भवद्वस्य दानवं खड्गपाणिनम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चे हृदे शूलेन निर्भिन्नं निर्ददन्त्रं विभूषितं रक्तरक्तीकृताङ्गश्च रक्तं विस्फारिते क्षणम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चे वेष्टितं नागपाशेन भ्रुकुटे भीषणाननां सपाशवामहस्तेन घृतं केशं च दुर्गया घृतं केशं च दुर्लया। ऐं ह्रीं क्लीं चामुण्डायै विच्चे वन्दे वाञ्छितलाभाय चरदातु कृतशेखरां वृषारूढां शूलधां शैलपुत्रे यशस्विनीं शैलपुत्रये नमः। ऐं ह्रीं क्लीं चामुण्डायै विच्चे दधानाकरपद्माभ्याम् अक्षमालां कमण्डलुं देवी प्रसीदतु मयि ब्रह्मचारी नुरत्तमा ब्रह्मचारी दुर्गायै नमः। ऐं ह्रीं क्लीं चामुण्डायै विच्चे पिण्डजप्रवरारूढा चण्डकोपास्त्रिकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता चन्द्रघण्टिका दुर्गादेव्यै नमः। ऐं ह्रीं क्लीं चामुण्डायै विच्चे सुरासम्पूर्णकलशं रुधिराप्तूतमेव च दधानां हस्तपद्भाभ्यां कुष्माण्डा शुभदास्तु मे कुष्माण्डा दुर्गादेव्यै नमः। ऐं ह्रीं क्लीं चामुण्डायै विच्चे सिंहागतगतां नित्यं पद्माञ्चितकरद्वयां शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी स्कन्दमाता दुर्गायै नमः। ऐं ह्रीं क्लीं चामुण्डायै विच्चे चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनीं शुभं दयात् देवी दानवघातिनी कात्यायनी दुर्गायै नमः। एकवेणी जपाकर्ण पुराणगणाखरस्थिता लम्बोष्ठीं कर्णिकाकर्णी तैलाभ्यक्तशरीरिणी वामपादो सल्लोह लताकण्टकभूषणा वर्धं मूर्धं ध्वजा कृष्णा कालरात्रि भयङ्करे श्वेतरूढे समारूढा श्वेताम्बरधता शुचिः
महागौरी शुभं दधान् महादेव प्रमोददा सिद्धं गन्धर्वयद्दाक्षैर्सुरेतेऽपिरैरपि सेव्यमाना सदा भूयात् सिद्ध्यदा सिद्ध्यदायिनी सिद्ध्यदा सिद्ध्यदायिनी ॐ नमयते। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे विद्युद्दामस्य भप्रभां रघुपति स्कन्धस्थितां भीषणां कन्याभिक्करवालखेटविलसत् धस्ताभिरासेवितां हस्तैश्चक्रधरालिखेटविशकां श्चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। कात्यायना प्रवक्ष्यामि मूर्तिं दशभुजां तथा त्रायाणामपि देवानाम् अनुकारणकारिणीम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे जटाजुटसमायुक्तार् मन्धेर्तु कृतशेखरां लोचनत्रयसंयुक्तां पद्मेन्दुसदृशाम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे हतसे पुष्पवर्णाभां सुप्रतिष्ठां प्रलोचनां नवयौवनसम्पन्नां सर्वाभरणभूषिताम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चे सुचारुदशनां तत पिन्नोन्नतां पयोधरां त्रिभङ्गं स्थानसंस्थानां महिषासुरमर्दिनीम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चे त्रिशूलं दक्षिणे दद्यात् खड्गं चक्रं क्रमादधः तीक्ष्णबाणं तथा शक्तिं वामितोऽपि न बोधता। ऐं ह्रीं क्लीं चामुण्डायै विच्चे खेटकं पूर्णचापञ्च पाशमं कुशमूर्ध्वतः घण्टा वा परशुं वापि वामतः सन्निवेशयेद। ऐं ह्रीं क्लीं चामुण्डायै विच्चे अधस्तात् महिषं तद वक्यं शरस्कं प्रदर्शयेद शिरच्छेदो भवद्वस्य दानवं खड्गपाणिनम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चे हृदे शूलेन निर्भिन्नं निर्ददन्त्रं विभूषितं रक्तरक्तीकृताङ्गश्च रक्तं विस्पारिते क्षणम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चे वेष्टितं नागपाशेन भ्रुकुटे भीषणाननां सपाशवामहस्तेन घृतं केशं च दुर्गया घृतं केशं च दुर्लया। ऐं ह्रीं क्लीं चामुण्डायै विच्चे वन्दे वाञ्छितलाभाय चरदातु कृतशेखरां वृषारूढां शूलधां शैलपुत्रे यशस्विनीं शैलपुत्रये नमः। ऐं ह्रीं क्लीं चामुण्डायै विच्चे दधानाकरपद्माभ्याम् अक्षमालां कमण्डलुं देवी प्रसीदतु मयि ब्रह्मचारी नुलत्तमा ब्रह्मचारी दुर्गायै नमः। ऐं ह्रीं क्लीं चामुण्डायै विच्चे पिण्डजप्रवरारूढा चण्डकोपास्त्रिकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता चन्द्रघण्टिका दुर्गादेव्यै नमः। ऐं ह्रीं क्लीं चामुण्डायै विच्चे सुरासम्पूर्णकलशं रुधिराप्तूतमेव च दधानां हस्तपद्भाभ्यां कुष्माण्डा शुभदास्तु मे कुष्माण्डा दुर्गादेव्यै नमः। ऐं ह्रीं क्लीं चामुण्डायै विच्चे
सिंहागतगतां नित्यं पद्माञ्चितकरद्वयां शुभदास्तु सदा देवी स्कन्धमाता यशस्विनी स्कन्धमाता दुर्गायै नमः। ऐं ह्रीं क्लीं चामुण्डायै विच्चे चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनीं शुभं दयात् देवी दानवघातिनी कात्यायनी दुर्गायै नमः। एकवेणी जपाकर्ण पुराणगणाखरस्थिता लम्बोष्ठीं कर्णिकाकर्णी तैलाभ्यक्तशरीरिणी वामपादो सल्लोह लताकण्टकभूषणा वर्धं मूर्धं ध्वजा कृष्णा कालरात्रि भयङ्करे श्वेतरूढे समारूढा श्वेताम्बरधता शुचिः महागौरी शुभं दधान् महादेवप्रमोददा सिद्धं गन्धर्वयद्दाक्षैर्सुरेतेऽपिरैरपि सेव्यमाना सदा भूयात् सिद्ध्यदा सिद्ध्यदायिनी सिद्ध्यदा सिद्ध्यदायिनी ॐ नमः।